ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोरध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय, त्वं वाङ्मयचस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं त्वत्तो जायते, सर्वजगदिदं त्वत्तिष्ठति, सर्वजगदिदं त्वयि लयमेष्यति, सर्वजगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् अवत्तवमनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं विन्दुरुत्तररूपं। नादः सन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः। निच्चृतगायत्री छन्दः गणपतिदेवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तचतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तै बिभ्राणं मूषकध्वजं। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतैः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। एतदथर्वशीर्षयोधीते सः ब्रह्म भूयाय कल्पते। स सर्वविघ्नैर्न बाध्यते स सर्वतः सुख मेधते। सायं धियानो दिवसकृतं पापं नाशयते प्रातर्धियानो रात्रिकृतं पापं नाशयते। सायं प्रातः प्रयुञ्जानो पापोद्भवते सर्वत्राधियानोपविघ्नो भवते। धर्मार्थकाममोक्षं च विन्दते। इदम् अथर्वशीर्षम् अशिष्याय न देयम्। यो यदि मोहाद्दास्यति स पापेयान् भवति। सहस्रावर्तनात् यं यं काम
धीते तं तं तनेन साधयेत् सहस्रावर्तनात् यं कामं दीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवते चतुर्थ्यां मनश्चन्न जपति स विद्यावान् भवते इत्यतथर्वणवाक्यं ब्रह्माद्यारवर्णं विद्यात्न विभेति कदाचनेति यो दूर्वाङ्कुरैर्जयति स वैश्रवणोपमो भवते यो लाजैर्जयति स यशोवान् भवते सः मेधावान् भवते यो मोदकसहस्रेण जयति स वाञ्छितफलमवाप्नोति यः साज्य समिद्भिर्जयति स सर्वं लभते स सर्वं लभते अष्टौ ब्रह्मणान् सम्यग् प्राह्यत्वा सूर्यवर्चस्वे भवते सूर्यग्रहे महानद्यां प्रतिभासन्निधौ वा जपत्वा सिद्धमन्त्रोन् भवते महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवते स सर्वविद् भवते य एवं वेद इत्युपनिषद। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तिष्ठति सर्वजगदिदं त्वयि लयमेष्यति सर्वजगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् अवत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं विन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निच्चृतगायत्री छन्दः गणपतिदेवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तचतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तै बिभ्राणं मूषकध्वजं
रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतैः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। एतदथर्वशीर्षयोधीते सः ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुख मेधते सायं धियानो दिवसकृतं पापं नाशयते प्रातर्धियानो रात्रिकृतं पापं नाशयते सायं प्रातः प्रयुञ्जानो पापोद्भवते सर्वत्राधियानोपविघ्नो भवते धर्मार्थकाममोक्षं च विन्दते इदम् अथर्वशीर्षम् अशिष्याय न देयम् यो यदि मोहाद्दास्यति स पापेयान् भवति सहस्रावर्तनात् यं काम धीते तं तनेन साधयेत् सहस्रावर्तनात् यं कामं दीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यां मनश्चन्न जपति स विद्यावान् भवति इत्यतथर्वणवाक्यं ब्रह्माद्यारवर्णं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्जयति स वैश्रवणोपमो भवति यो लाजैर्जयति स यशोवान् भवति सः मेधावान् भवति यो मोदकसहस्रेण जयति स वाञ्छितफलं वाप्नोति यः साज्य समिद्भिर्जयति स सर्वं लभते अष्टौ ब्रह्मणान् सम्यग् प्राह्यत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिभासन्निधौ वा जपत्वा सिद्धमन्त्रोन् भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषद। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तिष्ठति सर्वजगदिदं त्वयि लयमेष्यति सर्वजगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः
त्वां योगिनो ध्यायन्ति नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् अवत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं विन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निच्चृतगायत्री छन्दः गणपतिदेवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तचतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तै विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतैः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः एतदथर्वशीर्षयोधीते सः ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुख मेधते सायं धियानो दिवसकृतं पापं नाशयते प्रातर्धियानो रात्रिकृतं पापं नाशयते सायं प्रातः प्रयुञ्जानो पापोद्भवते सर्वत्राधियानोपविघ्नो भवते धर्मार्थकाममोक्षं च विन्दते इदम् अथर्वशीर्षम् अशिष्याय न देयम् यो यदि मोहाद्दास्यति स पापेयान् भवति सहस्रावर्तनात् यं काम धीते तं तनेन साधयेत् सहस्रावर्तनात् यं कामं दीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यां मनश्चन्न जपति स विद्यावान् भवति इत्यतथर्वणवाक्यं ब्रह्माद्यारवर्णं विद्यात् न विभेति कदाचनेति यो दूर्वाङ्कुरैर्जयति स वैश्रवणोपमो भवति यो लाजैर्जयति स यशोवान् भवति सः मेधावान् भवति यो मोदकसहस्रेण जयति स वाञ्छितफलं वाप्नोति यः साज्य समिद्भिर्जयति स सर्वं लभते स सर्वं लभते अष्टौ ब्रह्मणान् सम्यग् प्राह्यत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिभासन्निधौ वा जपत्वा सिद्धमन्त्रोन्भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषद। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम्
अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोरध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तिष्ठति सर्वजगदिदं त्वयि लयमेष्यति सर्वजगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् अवत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं विन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निच्चृतगायत्री छन्दः गणपतिदेवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तचतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तै बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतैः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। एतदथर्वशीर्षयोधीते सः ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुख मेधते सायं धियानो दिवसकृतं पापं नाशयते प्रातर्धियानो रात्रिकृतं पापं नाशयते सायं प्रातः प्रयुञ्जानो पापोद्भवते सर्वत्राधियानोपविघ्नो भवते धर्मार्थकाममोक्षं च विन्दते। इदम् अथर्वशीर्षम् अशिष्याय न देयम् यो यदि मोहाद्दास्यति स पापेयान् भवति सहस्रावर्तनात् यं काम धीते तं तनेन साधयेत् सहस्रावर्तनात् यं कामं दीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यां मनश्चन्न जपति स विद्यावान् भवति इत्यतथर्वणवाक्यं ब्रह्माद्यारवर्णं विद्यात्न विभेति कदाचनेति यो दूर्वाङ्कुरैर्जयति स वैश्रवणोपमो भवति यो लाजैर्जयति स यशोवान् भवति सः मेधावान् भवति
यो मोदकसहस्रेण जयति स वाञ्छितफलमवाप्नोति यः साज्य समिद्भिर्जयति स सर्वं लभते अष्टौ ब्रह्मणान् सम्यग् प्राह्यत्वा सूर्यवर्चस्वे भवते सूर्यग्रहे महानद्यां प्रतिभासन्निधौ वा जपत्वा सिद्धमन्त्रोन्भवते महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवते य एवं वेद इत्युपनिषद।